ओम नम शिवाय। आपण श्रवण करत आहात शिवस्तोत्र। एकाक्षराय रुद्राय अकारायात्मरूपिणे उकारायादिदेवाय विद्यादेहाय वै नमः। तृतीयाय मकाराय शिवाय परमात्मने सूर्याग्निसोमवर्णाय यजमानाय वै नमः। आग्नेयरुद्ररूपाय रुद्राणां पतये नमः। शिवाय शिवमन्त्राय सद्योजाताय वेदसे वामाय वामदेवाय वरदायामृताय ते अघोरायातिघोराय सद्योजाताय रहसे ईशानाय श्मशानाय अतिवेगाय वेगिने नमोऽस्तु श्रुतिपादाय ऊर्ध्वलिङ्गाय लिङ्गिने हेमलिङ्गाय हेमाय वारिलिङ्गाय जाम्बसे शिवाय शिवलिङ्गाय व्यापिने व्योमव्यापिने वायवे वायुवेगाय नमस्ते वायुव्यापिने तेजसे तेजसां नमस्ते ज्योतिव्यापिने जलाय जलभूताय नमस्ते जलव्यापिने पृथिव्यै चान्तरिक्षाय पृथिवीव्यापिने नमः। शब्दस्पर्शस्वरूपाय रसगन्धाय गन्धिने गणाधिपतये तुभ्यं गुह्यद्गुह्यतमाय ते अनन्ताय विरूपाय अनन्तानामयाय च शाश्वताय वरिष्ठाय वरिगर्भाय योगिने स्थितायां मध्ये आवर्यो मध्यवर्चसे गोप्त्रे हर्ते सदा कर्ते निधनायेश्वराय च।